ನಮಸ್ಕಾರ ಭಕ್ತರೆ ಇದು ತುಂಬಾ ಶಕ್ತಿಶಾಲಿ ಮಂಗಳವಾರ ಏಕೆಂದರೆ ಇವತ್ತು ಅಷ್ಟಮಿ ತಿಥಿ ಹಾಗೂ ಅಪರೂಪಕ್ಕೆ ಬರುವ ಬ್ರಹ್ಮಯೋಗವು ಮಂಗಳವಾರದ ದಿನ ಬಂದಿದೆ ಈ ಮಂಗಳವಾರ ನಾವು ತುಂಬಾ ದುರ್ಲಭವಾಗಿ ಸಿಗುವ ಮಂತ್ರವೊಂದನ್ನು ಕೇಳೋಣ ಇದು ಕನ್ಯಕಾಪರಮೇಶ್ವರಿ ಮಂತ್ರ ಈ ಮಂತ್ರ ನಿಮಗೆ ಎಲ್ಲೂ ಸಿಗುವುದಿಲ್ಲ ಇವತ್ತು ನಾವು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಸರ್ವಕಾಮಿತ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ ಈ ಫಲಗಳು ಯಾವುದೇ ಸಂಶಯವಿಲ್ಲದೆ ದೊರೆಯುತ್ತವೆ ಎಂದು ಈ ಮಂತ್ರದಲ್ಲೇ ಹೇಳಲಾಗಿದೆ ಜೊತೆಯಲ್ಲಿ ಈ ಮಂತ್ರ ಸಂಸಾರ ಬಂಧನದಿಂದ ಮುಕ್ತಿ ಕೊಡುತ್ತದೆ ಇವತ್ತಿನ ಜ್ಞಾನಾಮೃತ ಹೀಗಿದೆ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಹೇಳುತ್ತಾರೆ ಆತ್ಮವನ್ನು ಯಾರು ಶಸ್ತ್ರದಿಂದ ಕಡಿಯಲು ಸಾಧ್ಯವಿಲ್ಲ ಬೆಂಕಿಯಿಂದ ಸುಡಲು ಸಾಧ್ಯವಿಲ್ಲ ನೀರಿನಿಂದ ಒದ್ದೆ ಮಾಡಲು ಸಾಧ್ಯವಿಲ್ಲ ಮತ್ತು ಗಾಳಿಯಿಂದ ಹಾರಿಸಲು ಸಾಧ್ಯವಿಲ್ಲ ಎಂದು ಹಾಗಾಗಿ ಮೃತ್ಯುವಿನ ಬಗ್ಗೆ ಭಯ ಬೇಡ ಭಕ್ತರೆ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಜೈ ಕನ್ಯಕಾ ಪರಮೇಶ್ವರಿ ಮಾತೆ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ देवीं प्रणम्य सद्भक्त्या सर्वकामार्थ लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या क्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदान् लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदान् लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदान् लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदान् लभते नाथ सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदान् लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदान् लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदान् लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीं प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदान् लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवे देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ लभते लभतेनाथ सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभते लभतेनात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नाथ सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदान् लभते नाथ सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थ सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत् देवीम् प्रणम्य सद्भक्त्या सर्वकामार्थसम्पदा लभते नात्र सन्देहो देहन्ते मुक्तिमान् भवेत्